लक्षणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्धोऽनर्धो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्णुः धर्मयूपो महामखः नक्षत्रनेमि नक्षत्री चमक्षाम सहीहनः सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुघोषः सुकृतः सुहृतो मनोहरो जितक्रोधो वीरबाहो विदारणः स्वामनः स्ववशो व्यापी नैकात्मा नैककर्मकृतो वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृत् धर्मे सदक्षरमसक्षरम् अविज्ञाता सहस्रांशो विधाता कृतलक्षणः नभस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्गोप्ता कपीन्द्रो भूरिदक्षिणः सोमको अमृतपसोमः पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महाशस्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः श्रीमदश्रीदशाध्यक्षः महाशृङ्गकृतान्तकृतो महावराहो गोविन्दः सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदस्वाङ्गो जितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुगन्धा कण्ठपरशुः दारुणो द्रविणप्रदः त्रिविशुः सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामकः सामा निर्वाणं भेषजं विशको संन्यासकृशमस्यान्तो निष्ठा शान्तिपरायणः शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृतात्मा संक्षेप्ता क्षेमकृच्छुवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमताम्बरः